चन्द्रशेखर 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 पाहि मां चन्द्रशेखर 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 रक्ष मां रत्नसानुशरासनं रजताद्रिशृङ्गनिकेतनं शिञ्जिनीकृतपन्नगेश्वरमच्युताननसायकम् क्षिप्रदग्धपुरत्रयं त्रिदिवालयैरभिवन्दितं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः पञ्चपादपपुष्पगन्धपदाम्बुजद्वयशोभितं बाललोचनजातपावकदग्धमन्मथविग्रहम् भस्मदिग्धकलेवरं भवनाशनं भवमव्ययम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः मत्तवारणमुख्यचर्मकृतोत्तरीय देवसिन्धुतरङ्गशीकरसिक्तशुभ्रजटाधरं चन्द्रशेखरमाश्रये मभ किं करिष्यति वैयमः यक्षराजसकम्भगाक्षहरम्भुजङ्गविभूषणं शैलराजसुतापरिष्कृतचारुवामकलेभरम् श्वेडनीलगलं परश्वधारिणं मृगधारिणं चन्द्रशेखरमाश्रगे मम करिष्यति वैयवहा कुण्डलीकृतकुण्डलीश्वरकुण्डलं वृषवाहनं नारदादिभुवनेश्वरस्तु तव वैभवं भुवनेश्वरम् चन्द्रशेखरमाश्रगे मम किं करिष्यति वै यमः भेषजम्भवरोगिणामखिलापदामपहारिणम् दक्षयज्ञविनाशनं त्रिगुणात्मकं त्रिविलोचनं भुक्तिमुक्तिफलप्रदं सकलागसङ्गनिबर्हणं चन्द्रशेखरमाश्रगे मम किं करिष्यति वै भक्तवत्सलमर्चितं निधिमक्षयं हरिदम्बरं सर्वभूतपतिं परात्परमप्रमेयमनुत्तमं सोमवारि न भूहुताश न सोमपानिलकाकृतिं चन्द्रशेखरमाश्रये मम किं करिष्यति वै विश्वसृष्टिविदागिनं पुनरेव पालनतत्परम् संहरन्तमपि प्रपञ्चमशेषलोकनिवासिनं क्रीडयन्तमहर्निशं गणनाथयूतसमन्वितं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः शिवसन्निधौ यत्र कुत्र च यः पटेन्न हि तस्य भवेत् पूर्णमायुररोगतामखिलार्थसम्पदमादरं चन्द्रशेखर एव तस्य ददाति मुक्तिमयत्नतः चन्द्रशेखर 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 पाहि मां चन्द्रशेखर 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 रक्ष